श्री पांडुरंगाष्टकम पांडुरंगाष्टकाची रचना भगवान शंकराचार्यांनी केली शंकराचार्य ज्या वेळेला पंढरपूरला आले भगवान पंढरीश परमात्म्याच्या समोर उभे राहिले आणि त्यांच्या मुखातून श्री पांडुरंगाष्टक प्रगट झाले कारण शंकराचार्य हे भगवान शिवांचा अवतार आणि भगवान शिव हे पांडुरंगाचे पहिले वारकरी आणि म्हणून शंकराचार्यांच्या रूपात आल्याच्या नंतर त्या पांडुरंगाचं वर्णन भगवान शंकरच आचार्यांच्या रूपानं त्या ठिकाणी करत आहेत या पांडुरंग अष्टकाचा पाठ आजच्या व्हिडिओमध्ये आपण करणार आहोत महायोगपीठे तटे भीमरथ्याम् वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् तडिद्वाससन्निलमेघावभासम् रमामन्दिरम् सुन्दरं चित्प्रकाशम् वरं क्विष्ठिकायां समन्यस्तपादम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् प्रमाणं भवाब्धेरिदम् मामकानां नितम्बकराभ्याम् धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिपोष परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् पुरतौस्तुभालं कृतं कण्ठदेशे श्रियाजुष्टकेयूरकं श्रीनिवासम् शिवं शान्तमिटं वरं लोकपालम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् शरच्चन्द्रबिम्बाननं चारुहासं लसत्कुण्डलाक्रान्तगण्डस्थलाङ्गं जपारागबिम्बाधरं कञ्जनेत्रं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् किरीटोज्वलत्सर्वदिक्तान्तभागम् सुरैरर्चितं दिव्यरत्नैरनर्घैः त्रिभङ्गाकृतिं बरहमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् विभुं वेणुनादं चरन्तं दुरन्तम् स्वयं लीलयागोपवेशं दधानं गवां वृन्दकानन्दनं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् अजं रुक्मिणीप्राणसञ्जीवनन्तं परं धामकैवल्यमेकं तुरीयम् प्रसन्नं प्रपन्नार्तिहं देवदेवम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् तवम् पाण्डुरङ्गस्य वैपुण्यतमये पठन्ते कचित्तेन भक्त्या च नित्यम् भवाम्भोनिधिन्ते पितेर्त्वान्तकाले लयं शाश्वतं प्राप्नुवन्ति इति श्रीमच्छङ्कराचार्यविरचितं श्रीपाण्डुरङ्गाश्वकम् सम्पूर्णम् श्रीपाण्डुरङ्गार्पणमस्तु कुण्डलिका वरदा हरिविठल श्रीज्ञानदेव भगवान् की जय मौली ज्ञानेश्वर महाराज की जय जगद्गुरु तुकार महाराज की जय सद्गुरुजोग महाराज की जय सब संतन की जय